श्री शंभु स्तुति। श्री ब्रह्म महापुराण में भगवान शिव की अत्यंत प्रभावशाली स्तुति भगवान श्री रामचंद्र जी द्वारा 12 श्लोकों में की गई है। भगवान श्री रामचंद्र जी प्राणी मात्र के दुख और सुख का नाश करने तथा जगत कल्याण के लिए भगवान श्री चंद्रशेखर को बारंबार स्तुति पूर्वक इन्हीं श्लोकों से प्रणाम करते हैं। आइए इस परम कल्याणकारी शिव स्तुति को श्रवण करते हैं। अथ श्री शंभु स्तुति। नमामि शंभुं पुरुषं पुराणं, नमामि सर्वज्ञं पारभावं, नमामि रुद्रं प्रभुमक्षयं तं, नमामि सर्वं शिरसा नमामि, नमामि देवं परमाव्ययं तं, उमापतिं लोकगुरुं नमामि, नमामि दारिद्र्यविदारिणं तं, नमामि रोगापहरं नमामि, नमामि कल्याणमचिन्त्यरूपं, नमामि विश्वोद्भवबीजरूपं, नमामि विश्वस्थितिकारणं तं, नमामि संहारकरं नमामि, नमामि गौरीप्रियमव्ययं तं, नमामि नित्याक्षरमक्षरं तं, नमामि चेद्रूपमेयभावं, त्रिलोचनं तं शिरसा नमामि, नमामि कारुण्यकरं भवस्य, भयंकरं वापि सदा नमामि, नमामि दातारं वीक्षितानां, नमामि सोमेशं मेषमादौ, नमामि वेदत्रयलोचनं तं, नमामि मूर्तित्रयवर्जितं तं, नमामि पुण्यं सदसाध्यतीतं, नमामि तं पापहरं नमामि, नमामि विश्वस्य हितेरतं तं, नमामि रूपाणि बहूनि धत्ते, यो विश्वभोक्ता सदसत्प्रणीता, नमामि तं विश्वपतिं नमामि, यज्ञेश्वरं सम्प्रतिहव्यकव्यं, तथागतिं लोके सदा शिवो यः, आराधितो यश्च ददाति सर्वं, नमामि दानप्रियमेष्टदेवं, नमामि सोमेश्वरमस्वतन्त्रं, उमापतिं तं विजयं नमामि, नमामि विघ्नेश्वरनन्दिनाथं, पुत्रप्रियं तं शिरसा नमामि, नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि, नमामि गङ्गाधरमीशमीड्यम्, उमादेवं देववरं नमामि, नमाम्यजादीश पुरन्दरादि सुरासुरैरर्चितपादपद्मं, नमामि देवी मुखवादिनानाम्, ईक्षातमक्षेत्रितयं य ऐक्षत
पञ्चामृतैर्गन्धसुधूपदीपैर्विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। श्रीशां सदाशिवार्पणमस्तु। नमामि शम्भुं पुरुषं पुराणं, नमामि सर्वज्ञं पारभावं, नमामि रुद्रं प्रभुमक्षयं तं, नमामि सर्वं शिरसा नमामि। नमामि देवं परमाव्ययं तं, उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारिणं तं, नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं, नमामि विश्वोद्भवबीजरूपं, नमामि विश्वस्थितिकारणं तं, नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं, नमामि नित्याक्षरमक्षरं तं, नमामि चेद्रूपमेयभावं, त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य, भयङ्करं वापि सदा नमामि। नमामि दातारमवीप्सितानां, नमामि सोमेशं मेषमादौ, नमामि वेदत्रयलोचनं तं, नमामि मूर्तित्रयवर्जितं तं, नमामि पुण्यं सदसाध्यतीतं, नमामि तं पापहरं नमामि। नमामि विश्वस्य हितेरतं तं, नमामि रूपाणि बहूनि धत्ते, यो विश्वभोक्ता सदसत्प्रणीता, नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं, तथागतिं लोकसदाशिवो यः, आराधितो यश्च ददाति सर्वं, नमामि दानप्रियमेष्टदेवं। नमामि सोमेश्वरमस्वतन्त्रम्, उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं, पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदोषशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यं, उमादेवं देववरं नमामि। नमाम्यजादीश पुरन्दरादि सुरासुरैरर्चितपादपद्मं, नमामि देवी मुखवादिनानाम् ईक्षातमक्षेत्रितयं य ऐक्षत, पञ्चामृतैर्गन्धसुधूपदीपैर्विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः
सम्पूजितं सोम्यमहं नमामि। श्रीशां सदाशिवार्पणमस्तु। नमामि शम्भुं पुरुषं पुराणं, नमामि सर्वज्ञं पारभावं, नमामि रुद्रं प्रभुमक्षयं तं, नमामि सर्वं शिरसा नमामि। नमामि देवं परमाव्ययं तं, उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारिणं तं, नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं, नमामि विश्वोद्भवबीजरूपं, नमामि विश्वस्थितिकारणं तं, नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं, नमामि नित्याक्षरमक्षरं तं, नमामि चेद्रूपमेयभावं, त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य, भयङ्करं वापि सदा नमामि। नमामि दातारमवीक्षितानां, नमामि सोमेशं मेषमादौ, नमामि वेदत्रयलोचनं तं, नमामि मूर्तित्रयवर्जितं तं, नमामि पुण्यं सदसाध्यतीतं, नमामि तं पापहरं नमामि। नमामि विश्वस्य हितेरतं तं, नमामि रूपाणि बहूनि धत्ते, यो विश्वभोक्ता सदसत्प्रणीता। नमामि तं विश्वपतिं नमामि, यज्ञेश्वरं सम्प्रतिहव्यकव्यं, तथागतिं लोकसदाशिवो यः, आराधितो यश्च ददाति सर्वं। नमामि दानप्रियमेष्टदेवं, नमामि सोमेश्वरमस्वतन्त्रम्, उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं, पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यं, उमादेवं देववरं नमामि। नमाम्यजादीशपुरन्दरादि सुरासुरैरर्चितपादपद्मं, नमामि देवी मुखवादिनानाम् ईक्षातमक्षेत्रितयं य ऐक्षत, पञ्चामृतैर्गन्धसुधूपदीपैर्विचित्रपुष्पैर्विविधैश्च मन्त्रैः, अन्नप्रकारैः सकलोपचारैः, सम्पूजितं सोम्यमहं नमामि। श्रीशां सदाशिवार्पणमस्तु। नमामि शम्भुं पुरुषं पुराणं, नमामि सर्वज्ञ
सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि नमामि देवं परमाव्ययं तम् उमापतिं लोकगुरुं नमामि नमामि दारिद्र्यविदारिणं तं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि नमामि गौरीप्रियमव्ययं तं नमामि नित्याक्षरमक्षरं तं नमामि चेद्रूपमेयभावं त्रिलोचनं तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयंकरं वापि सदा नमामि नमामि दातारमवीर्षितानां नमामि सोमेशं मेषमादौ नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसाध्यतीतं नमामि तं पापहरं नमामि नमामि विश्वस्य हितेरतं तं नमामि रूपाणि बहूनि धत्ते यो विश्वगोप्ता सदसत्प्रणीता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथागतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमेष्टदेवं नमामि सोमेश्वरमस्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि नमामि देवं भवदोषशोक विनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमीड्यम् उमादेवं देववरं नमामि नमाम्यजादीश पुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादिनानाम् ईक्षातमक्षेत्रितयं य ऐक्षत पञ्चामृतैर्गन्धसुधूपदीपैर्विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोम्यमहं नमामि श्रीशां सदाशिवार्पणमस्तु नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि नमामि देवं परमाव्ययं
तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारिणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्याक्षरमक्षरं तं नमामि चेद्रूपमेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयंकरं वापि सदा नमामि। नमामि दातारमवीप्सितानां नमामि सोमेशं मेषमादौ नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसाध्यतीतं नमामि तं पापहरं नमामि। नमामि विश्वस्य हितेरतं तं नमामि रूपाणि बहूनि धत्ते यो विश्वभोक्ता सदसत्प्रणीता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथागतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमेष्टदेवं नमामि सोमेश्वरमस्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यं उमादेवं देववरं नमामि। नमाम्यजादीश पुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादिनानाम् ईक्षातमक्षेत्रितयं य ऐक्षत पञ्चामृतैर्गन्धसुधूपदीपैर्विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सौम्यमहं नमामि। श्रीशां सदाशिवार्पणमस्तु। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि। नमामि देवं परमाव्ययं तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारिणं तं नमामि रोगापहरं नमामि।
नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि नमामि गौरीप्रियमव्ययं तं नमामि नित्याक्षरमक्षरं तं नमामि चेद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयंकरं वापि सदा नमामि नमामि दातारमवीर्षितानां नमामि सोमेशं मेषमादौ नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसाध्यतीतं नमामि तं पापहरं नमामि नमामि विश्वस्य हितेरतं तं नमामि रूपाणि बहूनि धत्ते यो विश्वभोक्ता सदसत्प्रणीता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथागतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमेष्टदेवं नमामि सोमेश्वरमस्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि नमामि देवं भवदोषशोकविनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमीड्यम् उमादेवं देववरं नमामि नमाम्यजादीशपुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादिनानाम् ईक्षातमक्षेत्रितयं य ऐक्षत पञ्चामृतैर्गन्धसुधूपदीपैर्विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि श्रीशां सदाशिवार्पणमस्तु नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि नमामि देवं परमाव्ययं तं उमापतिं लोकगुरुं नमामि नमामि दारिद्र्यविदारिणं तं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं
नमामि संहारकरं नमामि नमामि गौरी प्रियमव्ययं तं नमामि नित्याक्षरमक्षरं तं नमामि चेद्रूपमेयभावं त्रिलोचनं तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयंकरं वापि सदा नमामि नमामि दातारमवीर्षितानां नमामि सोमेशं मेषमादौ नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसाध्यतीतं नमामि तं पापहरं नमामि नमामि विश्वस्य हितेरतं तं नमामि रूपाणि बहूनि धत्ते यो विश्वभोक्ता सदसत्प्रणीता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथागतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमेष्टदेवं नमामि सोमेश्वरमस्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमीड्यं उमादेवं देववरं नमामि नमाम्यजादीशपुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादिनानाम् ईक्षातमक्षेत्रितयं य ऐक्षत पञ्चामृतैर्गन्धसुधूपदीपैर्विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि श्रीशां सदाशिवार्पणमस्तु नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि नमामि देवं परमाव्ययं तं उमापतिं लोकगुरुं नमामि नमामि दारिद्र्यविदारिणं तं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि नमामि गौरी प्रियमव्ययं तं नमामि नित्याक्षरमक्षरं तं
नमामि चेद्रूपमेयभावं त्रिलोचनं तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयंकरं वापि सदा नमामि नमामि दातारमभीप्सितानां नमामि सोमेशं मे समादौ नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसाध्यतीतं नमामि तं पापहरं नमामि नमामि विश्वस्य हितेरतं तं नमामि रूपाणि बहूनि धत्ते यो विश्वभोक्ता सदसत्प्रणीता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथागतिं लोके सदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमेष्टदेवं नमामि सोमेश्वरमस्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि नमामि देवं भवदोषशोकविनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमीड्यम् उमादेवं देववरं नमामि नमाम्यजादीशपुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादिनानाम् ईक्षातमक्षेत्रितयं य ऐक्षत पञ्चामृतैर्गन्धसुधूपदीपैर्विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सौम्यमहं नमामि श्रीशां सदाशिवार्पणमस्तु नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञं पारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि नमामि देवं परमाव्ययं तं उमापतिं लोकगुरुं नमामि नमामि दारिद्र्यविदारिणं तं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि नमामि गौरीप्रियमव्ययं तं नमामि नित्याक्षरमक्षरं तं नमामि चेद्रूपमेयभावं त्रिलोचनं तं शिरसा नमामि नमामि कारुण्यकरं भवस्य
भयंकरं वापि सदा नमामि नमामि दातारमभीप्सितानां नमामि सोमेशं मेषमादौ नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसाध्यतीतं नमामि तं पापहरं नमामि नमामि विश्वस्य हितेरतं तं नमामि रूपाणि बहूनि धत्ते यो विश्वगोप्ता सदसत्प्रणीता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथागतिं लोके सदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमेष्टदेवं नमामि सोमेश्वरमस्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमीड्यं उमादेवं देववरं नमामि नमाम्यजादीशपुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादिनानाम् ईक्षातमक्षेत्रितयं य ऐक्षत पञ्चामृतैर्गन्धसुधूपदीपैर्विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोम्यमहं नमामि श्रीशां सदाशिवार्पणमस्तु नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञं पारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि नमामि देवं परमाव्ययं तम् उमापतिं लोकगुरुं नमामि नमामि दारिद्र्यविदारिणं तं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि नमामि गौरीप्रियमव्ययं तं नमामि नित्याक्षरमक्षरं तं नमामि चेद्रूपमेयभावं त्रिलोचनं तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयंकरं वापि सदा नमामि नमामि दातारमभीप्सितानां नमामि सोमेशं मेषमादौ
नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसाध्यतीतं नमामि तं पापहरं नमामि नमामि विश्वस्य हितेरतं तं नमामि रूपाणि बहूनि धत्ते यो विश्वभोक्ता सदसत्प्रणीता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथागतिं लोके सदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमेष्टदेवं नमामि सोमेश्वरमस्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमीड्यम् उमादेवं देववरं नमामि नमाम्यजादीशपुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादिनानाम् ईक्षातमक्षेत्रितयं य ऐक्षत पञ्चामृतैर्गन्धसुधूपदीपैर्विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोम्यमहं नमामि श्रीशां सदाशिवार्पणमस्तु नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञं पारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि नमामि देवं परमाव्ययं तं उमापतिं लोकगुरुं नमामि नमामि दारिद्र्यविदारिणं तं नमामि रोगापहरं नमामि नमामि कल्याणं चिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि नमामि गौरीप्रियमव्ययं तं नमामि नित्याक्षरमक्षरं तं नमामि चेद्रूपमेयभावं त्रिलोचनं तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि नमामि दातारमवीक्षितानां नमामि सोमेशं मेषमादौ नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसाध्यतीतं
नमामि तं पापहरं नमामि नमामि विश्वस्य हितेरतं तं नमामि रूपाणि बहूनि धत्ते यो विश्वभोक्ता सदसत्प्रणीता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथागतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमेष्टदेवं नमामि सोमेश्वरमस्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमीड्यम् उमादेवं देववरं नमामि नमाम्यजादीश पुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादिनानाम् ईक्षतमक्षेत्रितयं य ऐक्षत पञ्चामृतैर्गन्धसुधूपदीपैर्विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोम्यमहं नमामि श्रीशां सदाशिवार्पणमस्तु।